हरे नक्षत्रों अयं मुहूर्तस्य मुहूर्तस्तु मुहूर्तकाले सूर्यादीनां नवानाम् अत्यन्तानुकूल्यता फलसिद्धिरेव भवतु। पुष्पं पेटि तदेव लग्नं तदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे देवीं गृहं स्मरामि। यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतर्ध्रुवानीतर्मतर्मम। श्रुते सकलकल्याणभाजनं यत्र जायते वर्षस्तमजं नित्यं व्रजावरणं वरिं। सर्वदा सर्वकार्येषु नास्ति देशावमङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं वरेः। लाभस्तेषां जयस्तेषां कुलस्तेषां पराभवा येषां देवरस्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। यस्यद्व्रतवक्त्राद्यः पारिषद्याः परस्ततं विघ्नं विघ्नं जगतं विश्वक्सेनं तमाश्रये। स्रवतस्मार्तादिकं करमनिकलं येन सोत्रतं तस्मै समस्तवेदार्ध्यविदे विघ्नसे नमः। श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीमते घनसे नमः। भृगुपरीतृस्यवेभ्यो नमः। ओं नमस्तदसस्तदे नमस्तकीनां पुरोगाणां चक्षुषे नमो दिवे नमः पृथिव्ये सप्रदभां मे गोपाय। ये च सभ्या सभासदः तानिन्द्रियावदक्वरो सर्वमायुरुपासताम्। सर्वेभ्यो श्रीमहाभागवतेभ्यो नमः। उमामहेश्वराभ्यां नमः। शिशिवरन्दराभ्यां नमः। हरे आसनमन्त्रस्य पृथिव्यामेरो वृष्टेः सुतरञ्जन्दः श्रीकूर्मो देवता आसने विनियोगः। भूमि नमस्कारः। ओं मृदुत्वया धृता लोकादिवित्वमिष्णुना धृता पञ्चधारयमां देवीं पवित्रं गुरुजासनम्। अम्मनन्दासनाय नमः। विम्मिवलासनाय नमः। यं योगासनाय नमः। रं कूर्मासनाय नमः इति भूसिद्धिं कृत्वा ओं अपक्रामन्तभूतानि विशाजावरेदुभिक्षकाः अवतर्पन्ते भूताय भूता वंसिताः। ये भूतविघ्नकर्तारस्ते गच्छन्त्वाङ्घ्रया हरेः स्वाहा। ओं गोविन्दाय नमः। ओं विष्णवे नमः। ओं मधुसूदनाय नमः। ओं त्रिविक्रमाय नमः। ओं वामनाय नमः। ओं श्रीधराय नमः। ओं ऋषिकेशाय नमः। ओं पद्मनाभाय नमः। ओं दामोदराय नमः। ओं शङ्करसिंहाय नमः। ओं अच्युताय नमः। ओं जनार्दनाय नमः। ओं उपेन्द्राय नमः। ओं हरये नमः। ओं श्रीकृष्णाय नमः। ओं श्रीकृष्णपरब्रह्मणे नमः। हरे ओं वरुणशिवब्रह्मषि देवी गायत्री चन्द्रः परमात्मा देवता प्रणायामे विनियोगः। ओं भूः ओं भुवः ओं स्वः ओं महाञ्जनः तपः ओं सत्यमों तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओं मापो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्सुवम्। నక్షత్రం తీసుకుని ఎంత తీసుకోండి. కుడి మొత్తం కుడివైపు తొడ మీద పెట్టుకోండి. श्री गोविंद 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 श्री महाविष्णुराज्ञया वृत्तमानस्य अद्य ब्रह्मणः तदीवरार्धे श्वेतवराहकल्पे वैवस्वतन्वन्तरे कलिके प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीवेङ्कटाचलस्योत्तरदिग्भागे श्रीहोलराजलस्य परदिग्भागे श्रीरङ्गाः उत्तरप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे स्वगृहे भगवद्भागवताचार्याणां दधो अस्मृतमानेन व्यावहारिकतरुणेन स्वस्ति श्री प्रभवादिष्टिसंवत्सराणां मध्ये श्री क्रोधिनाम संवत्सरे दक्षिणायने शरदृतो कार्तीकमासे कृष्णपक्षे द्वितीयायां वासरः द्वितीयचतुर्थ्यायां वासरः वासरस्तु इन्दुवासरक्तायां शुभनक्षत्रा शुभयोगा शुभकरणाय मंगलवधेतं शिष्टायामस्यां सुहृदो अस्य देवदेवस्य श्री केदारेश्वर देवताभ्यो नमः। केदारेश्वर देवता बुद्धिस्य प्रीत्यद्धम्मस्य जीवान्यविमानस्य मुनिगोत्रोद्भवस्य प्रसादरावनामधेस्य नागमल्लेश्वरी नाम्न्या धर्मोत्रीदमस्य मम अनुकोण्डि धर्मोत्रीदमस्य दहकुटुम्बस्य दबान्धवस्य दप्रातवर्गस्य क्षेमस्तर्यधर्गजयायुरारोग्य सकल ईश्वरिदावृतं सकल मनोवञ्चावृतं जीवानस्य जीवान्योहकण्डायुरारोग्यदावलितं सकल मनोवञ्चावृतादि केदारस्य देवता परिपूर्णानुग्रह प्रदान योग्यदावलितं वस्य जीवान्मानस्य मुनिगोत्रोद्भवस्य वीराञ्जनेय नामधेस्य स्वरूपनाम्न्याः धर्मोत्रीदमस्य मम अनुकोण्डि धर्मोत्रीदमस्य दहकुटुम्बस्य दबान्धवस्य दप्रातवर्गस्य क्षेमस्तर्यधर्गजयायुरारोग्य सकल ईश्वरदावृतं सकल मनोवञ्चावृतं जीवान्मानस्योहसनादि केदारस्य देवता परिपूर्णानुग्रह प्रदान योग्यदावलिमानस्य सकल विद्या उद्योग व्यापारानुकूल्यदावलितं
మనస్సంకల్పద యోగ్యతా వరచితం యజమానమానస్య చిరంజీవ్యో నూతన నితిన నామ్యాతోః వర్గదాయిష్యా చిరంజీవ్యో సకల బాలాశోతమాబ్దిద్వారఖండాయురారోగ్యతావర్తం విద్యావరంగదాచితం సరస్వతీగణాక్షవిక్షారాచితం యజమానస్య చిరంజీవ్యో ऋषिदेवनामधीस्यावतद्वारस्याक्षवायुरारोग्यताचं विद्यावरङ्गताचं विद्यास्थानखण्डप्रयोगाचं सकल बालाशोतमाब्दिद्वारा अखंड आयुरारोग्यता वृन्दाद्रिकेदारसिद्धिदा विभो नानग्रप्रदायोग्यता यजमानमानस्य मुनिगोत्रोद्भवस्य नामधेस्य सहकुटुम्बस्यादभान्तवस्य क्षमायुरारोग्यता वलचितं दाद्रिकेदारसिद्धिदा विभो नानग्रप्रदादेन सकल विद्या उद्योग व्यापारानुकूल्यतार्थं मनस्संकल्पदा योग्यता मनकृतकारोग्यता वा योग्यता वलचितं दाद्रिकेदारसिद्धिदेवता बुद्धिस्य केदारसदेवताभ्यो नमः प्रीच्छन्दं यजमानस्य मनस्संकल्पदा योग्यता वलचितं केदारसदेवताभ्यो नमः विशेष वर्षे वर्षे प्रयुक्त श्री केदारसदेवता बुद्धिस्य वर्षे वर्षे प्रयुक्तं सहकुटुम्बस्यादभान्तवस्यादभ्रातर्गस्य क्षेमस्तर्यदर्घविजयायुरारोग्य सकल ईश्वर्यता वलचितं सकल मनोवञ्चावलचितं सकल मनोभीष्टपदार्थं यजमानस्य धर्म अर्थ काम मोक्ष चतुर्थफलभुजार्थं इच्छन्तम् इष्टकाम्यार्थं सत्सन्तानसौभाग्यसुफलावाप्यर्थं यजमानस्य यजमान्योः अखण्डाचन्द्रार्कमंस्याभिवृच्छन्तं यजमानस्य वर्षे वर्षे प्रयुक्त केदारसदेवतामध्यस्य केदारसदेवताभिवृच्छतं कल्पोक्तप्रकारेण यावच्छक्ति ध्यानावाहनादि षोडशोपचारपूजां करिष्ये आदौ तदङ्गत्वेन कलशाराधनं करिष्ये आदौ निर्विघ्ननिर्वाचितं महागणाधिपतिपूजानं च करिष्ये महागणाधिपतिपूजानं च करिष्ये ओम गणानां त्वा गणपतिं भवामहे कविं कवीना मुपमस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनस्फुरन्नं नवदिविश्रीदसादनं श्रीमहागणाधिपतिदेवताय नमः आवाहनं समर्पयामि महागणाधिपतिदेवताय नमः आसनं वदो आवाहयामि आसीनात्मनि गुరించి గణపతి చూపించి అలాంటి अरे ओम महागणाधिपतिदेवताय नमः वद्దు అవి కాదు महागणाधिपतिदेवताय नमः ध्यायामि ध्यानं समर्पयामि आवाहनं समर्पयामि आसनार्थं पुष्पाञ्जलिं समर्पयामि पुष्पं पेट्टि आसनार्थं पुष्पाञ्जलिं समर्पयामि महागणाधिपतिदेवताय नमः आकुतो मूడు సార్లు జపించండి అట్లా చూపించి దాంట్లో పోసుకోండి महागणाधिपतिदेवताय नमः पाद्यं समर्पयामि महागणाधिपतिदेवताय नमः अर्घ्यं समर्पयामि महागणाधिपतिदेवताय नमः आचमनं समर्पयामि महागणाधिपतिदेवताय नमः आकुतो దీంచాలండి महागणाधिपतिदेवताय नमः औपचारिक प्रोक्षण स्नानं समर्पयामि महागणाधिपतिदेवताय नमः प्रोतेन उर्जामि पुष्पं నీళ్ళలో ఉంచాలి పెట్టేసింది प्रोतेन उर्जामि प्रोतार्थं पुष्पाञ्जलिं समर्पयामि నీళ్ళలో ఉంచుతే प्रोतार्थं पुष्पाञ्जलिं समर्पयामि రెండు నక్షత్రాలు వేసింది वस्त्रोत्तरयार्धमक्षदानं समर्पयामि ऊर्ध्ववेदाभरणार्धं अक्षदानं समर्पयामि पुष्पाञ्जलिं समर्पयामि पुष्पं తీసుకుని గంధం తల్లండి పుష్పంతో గంధం गन्धद्वारान्तरादर्शामित्यपुष्टाङ्गरीषणे ईश्वरेकं सर्वभूतानां दाभिहोपक्वयश्रियं दिव्यश्रीचन्द्रं समर्पयामि दिव्यश्रीचन्द्रानन्तरं हरिद्रकपुष्पपूजानं च करिष्ये नक्षत्र తీసుకుని పూజ చేస్తుంది ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम गणाधिपतये नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचन्द्राननाय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम श्रीमहागणाधिपतिदेवताय नमः नानाविधपरिमलपत्रपुष्प अक्षदानं समर्पयामि परिमलधूपमाघ्रापयामि परोमात्रया धर्मावधानानदेवहित्वा मन्वस्नुवन्ते उभेते विस्मरसे पृथिव्या विष्णोदेवत्वं परमस्य विश्वेः वेदोपासरवनो लोपादिजलोपादिवासिताः उदा ब्रह्मचदावदा सूर्यस्य रश्मिभिः परिमलधूपमाघ्रापयामि महागणाधिपतिदेवताय नमः परिमलधूपमाघ्रापयामि प्रत्यक्षदीपं दर्शयामि महागणाधिपतिदेवताय नमः प्रत्यक्षदीपं दर्शयामि प्रत्यक्षदीपं दर्शयामि ओम नमो विष्णवे महागणाधिपतिदेवताय नमः सहस्राब्दं मध्ये मध्ये समर्पयामि आद्यं समर्पयामि आचमनं समर्पयामि मुखवासनार्थं ताम्बूलार्थं नक्षत्रस्य ताम्बूलार्थं अक्षदानं समर्पयामि सुरासुरसिरवरत्नावलीविगताङ्ग्रहे विघ्नान्धकारसूर्याय विश्वक्सेनाय नमः विश्वक्सेनाज्ञे हस्तादन्नस्यान्तप्रयोदयात् तत्पुरुषाज्ञे वक्रतुण्डादिपस्मरन्नो दन्तिप्रयोदयात् पदारन्दियोधुनिर्विं पुष्पाञ्जलिं समर्पयामि नक्षत्र తీసుకోండి
पूजा भगवान् सर्वात्मकः महागणाधिदेवता नमः सुप्रीतः प्रसन्नो वरदो वधुर्महागणाधितादिविषणारवन्दार्पितमस्तु महागणाधिपतिप्रसादं यजमानस्य शिरसा गृह्णामि बहुदायि पुरुषः यथास्थानमद्वासयासोगणार्थं क्षिपाय वरदागमनाय च हरिः मां मदपुण्याहं पञ्चावराञ्जोत्र्या नाहुया विभुजेति करगन्धारासिद्धिर्भरापूर्या अदपुण्याहं पञ्चावराञ्जोत्र्या नाहुया विभुजेति करगन्धारासिद्धिर्भरापूर्या धारासु सप्तस्य जवानशेषो सरस्वरिस्य परिभोरिदेशो अमो विगृह्णन् प्रतिपादयिष्ये गृणोमदत्तागं सुचरकं सुचर्मा आपो वा अदकं सर्वमस्य भूतान्यावः प्रणवापसवः आपो मृतमापो नमाप सम्राडापो विराडाप सर्वाडावच्छिन्दागं शापो ज्योतिं शाप सत्यमाप सर्वा देवता आपो वोद्भवस्वराभवम तस्मिन् कलशे पुष्पं गन्ध अक्षन्तुलु पुष्पं अक्षन्तुलु हस्तेनाचाद्य सर्वतीर्थजलमभ्यच्च सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विष्णुवादोद्भवं शुद्धं सर्वमङ्गलदायिका ब्रह्मणा समृतविच्चमन्त्रभूतं तवावहं कावेरी तुङ्गभद्रा च कृष्णवेणीति गौतमी भागीरथी विख्याता पञ्चङ्गा प्रकीर्तिताः कूचाग्रराक्षाञ्जिन्देतत्कृपयुगादिनः त्वां ह्यर्पयामि कुम्भेऽस्मिन् साफल्यं कुरु कर्मसु वृक्षदा समुद्भूता शाखाया पल्लवत्वचः युष्मान् कुम्भ्यर्पयामि सर्वदोषावरत्ते नारिकेलसमुद्भूता तनेत्राहरसम्मता शिखयादृतं सर्वपापं पीडाञ्चमेनता सहिरत्नानि दाशुदे सुवाति सवितावकः तं भागं चित्रमीमहे सहिरत्नानि दाशुदे सुभाति सवितावकः तं भागं चित्रमीमहे करके वाञ्छभौतिकमावाहयामि करके वाञ्छभौतिकमावाहयामि जलेवं सर्वतीर्थजलमावाहयामि आधारे पृथ्वीमावाहयामि गङ्गाद सर्वतीर्थजलाय नमः पुष्पविष्टेनि गंगाद सर्वतीर्थजलाय नमः पुष्पिणासनं परिकल्पयामि गंगाद सर्वतीर्थजलाय नमः आज्यं समर्पयामि महागणगंगा सर्वतीर्थजलाय नमः आज्यं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि औपचारिक प्रोक्षण स्नानं समर्पयामि पुष्पं नीलं चलितसेमि प्लोतेन मृजामि प्लोतार्धं पुष्पाञ्जलिं समर्पयामि वस्त्रोत्तरयार्धं वस्त्रोत्तरयं समर्पयामि वस्त्रोत्तरयार्धं वस्त्रोत्तरयं समर्पयामि वस्त्रोत्तरयार्धं वस्त्रोत्तरयं समर्पयामि ऊर्ध्वं कपितावनार्धं अक्षराणि समर्पयामि पुष्पमालिकां धारयामि दिव्यश्रीचन्दनं समर्पयामि गन्धं दिव्यश्रीचन्दनं समर्पयामि दिव्यश्रीचन्दनं समर्पयामि दिव्यश्रीचन्दनानन्तरं पुष्पपूजां समर्पयामि धूपमाघ्रापयामि अग्रक्लीनान् प्रधानानदेवहित्वा वन्वस्तवन्दिभेदे उद्मरासे पृथिव्या विष्णोदेवत्वं परमस्य विश्वेः परिमलधूपमाघ्रापयामि प्रत्यक्षदेवं दर्शयामि गंगाधरजलाय नमः प्रत्यक्षदेवं दर्शयामि कृष्णाक्रमाणवस्य वयदा निवस्वसे इन्द्रस्तयुज्यस्तका गंगाधरतीर्थजलाय नमः अहमत्न्यप्रतिजातिमादानासे देवमापाः प्रत्यक्षदेवं दर्शयामि साक्षात् धूपदीपानन्तरं दुग्धा आचमनं समर्पयामि प्रत्यक्षदेवं समर्पयामि नमस्करोमि निवेदयामि ओं नमो नारायणाय ओं नमो भगवते वासुदेवाय ओं नमो विष्णवे मध्ये मध्ये वान् समर्पयामि वाद्यमध्यवाचमनं समर्पयामि गंगाधरतीर्थलाय नमः नक्षत्र पुष्पालि गंगाधरतीर्थलाय नमः सकलोपचार पूजां समर्पयामि मातृगणाश्रदाः कुक्षोतसागरा सर्वा सप्तद्वीपावसुन्दरा ऋग्वेदजुर्वेदसामवेदोक्ततरः अङ्गैः सहिता सर्वे कलसन्तु समासदाः आयान्तश्रीकेदारसनेता पूजार्थं दुर्दिक्षयकारकाः कलशोदकेन देवम् अनिल् कलशलो नीलु देवम् आत्मानं निलितुकोंडि
फलशोदकेन देवम् आत्मानं पूजाद्रव्याणि सम्प्रोक्ष्य सुजीवो व्यावृतस्वजीनाकं दिगम्यनां यद्भरकं दिव्यः रतेन सत्यं व्रतदाव आयन्न शुचिजन्मानसुजपावकाः फलशोदकेन देवमात्मानं पूजाद्रव्याणि सम्प्रोक्ष्य गंगाधरतीर्थजलाय नमः सकलोपचारपूजान् समर्पयामि सकलोपचारपूजान् समर्पयामि श्रेयजातश्रेयानर्याय द्रव्यो दृभ्यो दधाति श्रीमसानाभूत्मायन् भवन्तु चासिमिथामिद्रो ओम मेदिनी देवी वसुंधरी सयाद्वसुधा देवी वासवी ब्रह्मोच्चनागं स्तोत्रं विष्णुरमणः हरे ओम अमृतेन सवर्तमानो निवेशन मृतमत्यञ्जरण्येन सवितारये देवो याद्रवापो गत्मोवन्ति देवस्वदस्व विष्णुभवा वाचिससङ्गतेः हरे ओम अग्निर्मोदादिवत्पतिः प्रतिव्याय महापागं रेतागं जन्मधि ओम अग्निर्मोदादिवत्पतिः जन्मधि नागिचिलाते ओम उद्बुद्धस्याग्ने विधावने अष्टावने समुजे दामञ्च महागरुण्वद्वस्वादिनो विवानमन्वादागुंसे त्वैततन्तमेतो ओम बृहस्पतिर्यः आद्यवद्विवादि कृतमुज्जेन श्रीदेशवत्सत्तावजातस्मादनदे चित्रम् ओम सुक्रन्ते अन्यजेतन्ते अन्युर्व्याने ज्योरिवासी विश्वाहिमाय आवशेषदावो भद्रादे पुष्पनिरत्रात्रस्तु ओम शिवज्ञसरोजा संवादो वाद्रवावस्त्रधातुनो देविष्टावं देवेज्ञोरस्रवन्दनः ओम मोषाणपरावरदीति विष्णुविष्णया सह ओम केतुं नृण्यवेते वेशमर्याशेषविशुद्धिरजायधा ओम रे ओम अवक्र ब्रह्म विजवानस्य सकलमनस्सङ्कल्पदायोग्यतावचितं रचना वञ्जकरिष्यन्नाद केदारसरदेवताय नमः विशेष प्राणप्रतिष्ठा पूजानं करिष्ये రెండు నక్షత్ర పుష్పాలు స్వామి పాదం దగ్గర వేసినాను हरे ओम केदारसदेवता विद्या प्रारंभः ध्यानमसनेते वरुणस्मासु चक्षुः वरप्राणविहारेहि भोगं जोक्पस्येम सूर्यवच्चरन्तामरपदेवरयानस्तस्ति मृतिमि भणिरवापमाप प्राणिनिवेधास्तानमुपक्वैते स्थापयामि पूजयामि ध्यानं सोलं डमरकं जीवाददानं हस्तयुग्मके केदारदेवमीशानं ध्याये त्रिपुरगात्रिं केदारसदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि नमस्कारं చేసుకోండి ధ్యాయామి ధ్యానం సమర్పయామి ఆకుతో స్వామివారి మీద పక్కన చూపించి అన్ని దాంట్లో పోసుకోండి హరే ఆవాహనం జగరిష్యే ఆవాహనం కైలాసకరే రమ్యే 5 సార్లు ఓం కైలాసకరే రమ్యే పార్వత్యాసీత ప్రభో ఆగచ్చదేవ దేవైసా మద్భక్త్యా చంద్రజేకర కేదారసదేవతాభ్యో నమః ఆవాహనం సమర్పయామి ओम केदारसदेवताय नमः कैलासकरे रम्ये पार्वत्यासीत प्रभो गच्छदेव देवेशा मद्भक्त्या चन्द्रशेखर केदारसदेवता नमः आवाहनं समर्पयामि आसनार्थं पुष्पाञ्जलिं समर्पयामि ओ पुष्पम् अक्षतरो स्वामी पादाल वेसेमि आसनं समर्पयामि सुरासुररत्नाभृतिदत्ताम्बुजा केदारदेवमद्दत्तमासनं प्रतिगृह्यताम् केदारसदेवताय नमः आसनं परिकल्पयामि केदारसदेवताय नमः आसनं परिकल्पयामि आसनं समर्पयामि ओम गंगाधरमवस्तेषु त्रिलोचनवशुद्भुजा मोक्षकासनं स्थारकाय नमोस्तव केदाराय नमो नमः केदारसदेवताय नमः आद्यं समर्पयामि देवताय नमः आद्यं समर्पयामि गंगाधरमवस्तेषु त्रिलोचनवशुद्भुजा मोक्षकासनं स्थारकाय नमो नमः केदारसदेवताय नमः आद्यं समर्पयामि हस्ताल దగ్గర చూపించి రెండు సార్లు अरम अर्घ्यं गृहाणा भगवन् भक्त्या तत्त्वमहेश्वरा प्रयच्छ मे मनस्तुष्टिं भक्त्यानाम् अष्टदायकं केदारसेवताय नमः अर्घ्यं समर्पयामि ओम मुखनिजा स्वामी मुखनिजा मुनिभर्नाथमख्यरक्तमाख्यत विभव केदारदेव भगवान् गृहाणाचरन् विभव केदारसदेवताभ्यो नमः आचमनं ददामि आचमनार्थं समर्पयामि केदारदेव भगवान् सर्वलोकेश्वर प्रभो मधुपर्कं प्रदास्यामि गृहाणार्थं शुभानवे केदारसदेवताय नमः मधुपर्कं समर्पयामि मधुपर्कं समर्पयामि ओम सानं पंचावृते देवै ततसुद्धोगदैगवे गृहाण गौरी रमण भक्त तद्भक्तेन मया दत्तमनुत्पदं केदारसदेवताभ्यो नमः स्नानं समर्पयामि चावृतनानं समर्पयामि तदर्थं उदकं समर्पयामि अट्टगो
उदकम् उदकं समर्पयामि ओम नदीजलं समायुक्तं मया दत्तमनोत्तमं स्नानं स्वीकृतेवेशा सदा शिवनमोहस्तते केदारसदेवताय नमः शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानन्तरं वस्त्राधनं वस्त्रयुक्तं समर्पयामि రెండు పుష్పాలు అక్షంతలు పద్యముందా ఇయం మనోహరదప్రభం దదామేవ దేవేశ భక్త్యానాం ప్రతిగుహ్యతాం కేదారసదేవతాయ నమః వస్త్రయుగ్మం సమర్పయామి ఐదు పెడతా జొన్న కొంచెం రాసి స్వామి గారికి అంటించండి. జొన్న రొట్టె ముంచి జొన్న ఆశీర్వదించండి. అమ్మాయికి సమర్పయామి సమర్పయామి సమస్త గంధద్రవ్యాణాం దేవత్యమసి జన్మభూః భక్త్యా సమర్పితం ప్రీత్యా మధుగంధాదిగుహ్యతాం కేదారసదేవతాయ నమః గంధాన్ సమర్పయామి పుష్పంతో గంధం తల్లండి గంధాన్ సమర్పయామి గంధద్వారాంధరాదర్శామి ఉష్టాం గరీషణేయం ఈశ్వరీకం ద్రౌపతానాం తామిహోపక్వై ఇవద్దు అవి అవే కొద్ది దాంట్లో పలసగా కొద్ది చొక్క శ్రీరామకృష్ణేశ్వరీకం ద్రౌపతానాం తామిహోపక్వై శ్రియం దివ్యశ్రీచంద్రం సమర్పయామి దివ్యశ్రీచంద్రానంతరం అక్షతోజభావైనా భక్తానామక్షదం పదం దదాసినాథమక్తే రక్షతే ప్రియతాం భగవాన్ కేదారసదేవతాం నమః అక్షదానం సమర్పయామి రెండు అక్షతలు వేసేయండి అక్షదానం సమర్పయామి ఓం కల్పవృక్షపశోనైస్త్యం పూర్వైరభ్యతైసురైః కుంకుమైవాద్భిరేదానీమత్యదాన్నయా కేదారసదేవతాం నమః పుష్పాన్ని పూజయామి రెండు పుష్పాలు వేసే పుష్పాన్ని సమర్పయామి తదింద్రాదలోకమాల పూజానంజగేన శివస్య దక్షిణభాగే బ్రహ్మణే నమః ఉత్తరభాగే విష్ణవే నమః మధ్యే కేదారేశ్వర దేవతాయై నమః కేదారేశ్వరాయ నమః హరే ఓం కేదారసదేవతాయై నమః దూరగంధి దేవతాభ్యో నమః హరే ఓం దూరగంధి దేవతాభ్యో నమః రెండు నక్షత్ర పుష్పాలతో గంధాలను వేసినాను ఓం దూరగంధి దేవతాయ నమః స్థాపయామి పూజయామి ధ్యాయామి ధ్యానం నమస్కారం చేసుకోండి ధ్యాయామి ధ్యానం సమర్పయామి ఆకుతో ఒకసారి నీళ్ళు చూపించండి ఓం కేదారసదేవతాభ్యో నమః విష్ణుచక్రవేదైదానతదేవం సోమవస్య ఆగమంతరే ఓం నాగరాజమావాహయామి సహస్రశీర్షమావాహయామి అనంతమావాహయామి శేషమావాహయామి సూత్రే శేషాయ నమః ఆసనం పరికల్పయామి రెండు అక్షరాలు వేసేయండి సూత్రే శేషాయ నమః అక్షదానం సమర్పయామి సూత్రే శేషాయ నమః ఆకుతో మూడు సార్లు నీళ్ళు చూపించండి ఆద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆజవనం సమర్పయామి పుష్పాంజలం సమర్పయామి ఒక పుష్పం పెట్టేయండి పుష్పాంజలం సమర్పయామి గంధద్వారాంధరాదర్శాం నిత్యపుష్టాం గరీషణేయం గంధద్వారాంధరాదర్శాం నిత్యపుష్టాం గరీషణేయం ఈశ్వరీకం ద్రౌపతానాం చామిహోపక్వై శ్రియం దివ్యశ్రీచందనం సమర్పయామి దివ్యశ్రీనామృష్పూజానం జగరిష్యే హరే ఓం అధాంగ పూజానం కేదారసదేవతాయ నమః అధాంగ పూజానం జగరిష్యే జంగే పూజయామి ఓం కామరూపాయ నమః జననే పూజయామి ఓం హరాయ నమః గురుం పూజయామి ఓం త్రిపురాంతకాయ నమః గుఖ్యం పూజయామి ఓం భవాయ నమః అగ్నిం పూజయామి ఓం గంగాధరాయ నమః నాభిం పూజయామి ఓం మహాదేవాయ నమః ఉదరం పూజయామి ఓం పశుపతయ నమః హృదయం పూజయామి ఓం పినాకినే నమః హస్తాన్ పూజయామి ఓం పశుపతయ నమః ఓం శివాయ నమః భుజం పూజయామి ఓం శ్రీకంఠాయ నమః కంఠం పూజయామి ఓం విరూపాక్షాయ నమః ముఖం పూజయామి ఓం త్రినేత్రాయ నమః నేత్రాన్ పూజయామి ఓం రుద్రాయ నమః లలాటం పూజయామి ఓం సర్వాయ నమః శిరః పూజయామి ఓం చంద్రమౌళయ నమః మౌళిం పూజయామి ఓం పశుపతయ నమః సర్వాన్ లింగాని పూజయామి ఓం శివాయ నమః ఈశ్వరాయ నమః ఓం శంభవే నమః ఓం పినాకినే నమః ఓం శశిశేఖరాయ నమః అక్షంతలు ఉన్నాయా పూలు ఉన్నాయా ఇంకా పూలు కావాలి తీసుకోండి ఓం శశిశేఖరాయ నమః ఓం వామదేవాయ నమః ఓం విరూపాక్షాయ నమః ఓం కవర్ధినే నమః ఓం నీలలోహితాయ నమః ఓం శంకరాయ నమః ఓం విష్ణువల్లభాయ నమః ఓం విష్ణువల్లభాయ నమః
ओम श्रीकृष्णाय नमः ओम अंबिकानाथाय नमः ओम श्रीकंठाय नमः ओम भक्तवत्सलाय नमः ओम भवाय नमः ओम सर्वाय नमः ओम त्रिलोकेशाय नमः ओम श्रीकंठाय नमः ओम शिवाप्रियाय नमः ओम उग्राय नमः ओम कपालिने नमः ओम कवारणे नमः ओम कामारये नमः ओम अंधकासुरोशोधनाय नमः ओम गंगाधराय नमः ओम ललाटाक्षाय नमः ओम कालाकालाय नमः ओम कृपानधे नमः ओम भीमाय नमः ओम वरसहस्ताय नमः ओम मृगपाणे नमः ओम जटाधराय नमः ओम कैलासवासिने नमः ओम कवचने नमः ओम कठोराय नमः ओम त्रिपुरांतकाय नमः ओम वृषांकाय नमः ओम वृषभारूढ़ाय नमः ओम भस्मोद्दूर्त विग्रहाय नमः ओम सामप्रियाय नमः ओम स्वरमयाय नमः ओम त्रयीमूर्तये नमः ओम मनीश्वराय नमः ओम सर्वज्ञाय नमः ओम परमात्माय नमः ओम सोमसूर्याग्निलोचनाय नमः ओम अभिषे नमः ओम विघ्नवयाय नमः ओम सोमाय नमः ओम पंचवक्त्राय नमः ओम सदाशिवाय नमः ओम विश्वेश्वराय नमः ओम वीरभद्राय नमः ओम गणनदये नमः ओम प्रजापतये नमः ओम हिरण्यरेतसे नमः ओम दुर्दर्शाय नमः ओम गिरीशाय नमः ओम गीरिशाय नमः ओम अनघाय नमः ओम भुजंगभूषणाय नमः ओम भर्गाय नमः ओम गिरितन्विने नमः ओम गिरिप्रियाय नमः ओम कृतिवासते नमः ओम पुराराधये नमः ओम भगवते नमः ओम प्रमदाधिपाय नमः ओम मृत्युंजयाय नमः ओम सूक्ष्मतरवे नमः ओम जगद्व्यापिने नमः ओम जगद्गुरवे नमः ओम योगकेशाय नमः ओम सिंहासेनजनकाय नमः ओम जानुक्रमाय नमः ओम रुद्राय नमः ओम भूतवते नमः ओम स्थाणवे नमः ओम महिर्बुद्ध्याय नमः ओम दिगंबराय नमः ओम अष्टमूर्तये नमः ओम अनेकात्मने नमः ओम सात्विकाय नमः ओम शुद्धविग्रहाय नमः ओम शाश्वताय नमः ओम कंडवरसवे नमः ओम अजाय नमः ओम पाशमोचनाय नमः ओम मृडाय नमः ओम वसुपतये नमः ओम देवाय नमः ओम महादेवाय नमः ओम अव्ययाय नमः ओम हरे नमः ओम पोषदन्तविधे नमः ओम अभिग्राय नमः ओम दक्षाध्वरहराय नमः ओम हराय नमः ओम भगनेत्रविधे नमः ओम अव्यक्ताय नमः ओम सहस्राक्षाय नमः ओम सहस्रवदे नमः ओम अपवर्गप्रदाय नमः ओम अनन्ताय नमः ओम तारकाय नमः ओम परमेश्वराय नमः अतोरगंधि देवताय नमः देवपूजारं जगर्षे परादेवता रक्षितस्य पूज्यस्ते ओम शिवाय नमः प्रथम ग्रंथिं पूजयामि ओम शांताय नमः द्वितीय ग्रंथिं पूजयामि ओम महादेवाय नमः तृतीय ग्रंथिं पूजयामि ओम वृषभध्वजाय नमः चतुर्थ ग्रंथिं पूजयामि ओम गौरीशाय नमः पंचम ग्रंथिं पूजयामि ओम रुद्राय नमः षष्ठ ग्रंथिं पूजयामि ओम वसुमते नमः सप्तम ग्रंथिं पूजयामि ओम भीमाय नमः अष्टम ग्रंथिं पूजयामि ओम त्र्यंबकाय नमः नवम ग्रंथिं पूजयामि ओम नीललोहिताय नमः दशम ग्रंथिं पूजयामि ओम हराय नमः एकादश ग्रंथिं पूजयामि ओम स्मरहराय नमः द्वादश ग्रंथिं पूजयामि ओम भर्गाय नमः त्रयोदश ग्रंथिं पूजयामि ओम स्वयंभुवे नमः चतुर्दश ग्रंथिं पूजयामि ओम सर्वाय नमः पंचदश ग्रंथिं पूजयामि ओम सदाशिवाय नमः षोडश ग्रंथिं पूजयामि ओम ईश्वराय नमः सप्तदश ग्रंथिं पूजयामि ओम उग्राय नमः अष्टादश ग्रंथिं पूजयामि ओम श्रीकंठाय नमः एकोनविंशति ग्रंथिं पूजयामि ओम नीलकंठाय नमः विंशति ग्रंथिं पूजयामि ओम केदारेश्वराय नमः एकविंशति ग्रंथिं पूजयामि नानाविधपरिमलपुष्पक्षदानं समर्पयामि ओम हरण्ये नमः ओम वौष्णे नमः ओम क्षोण्ये नमः ओम मक्ये नमः कुंकुम ओम केदारेश्वर देवताये नमः नानाविधपरिमलपुष्प अक्षदानं समर्पयामि नानाविधपरिमलपुष्प भक्षदाने परमात्रयादनवावधानादेवहित्वावन्वस्त्रवन्ति वेदेवस्मरति वृद्ध्या विष्णोदेवत्वं परमस्तिस्तेः येदोपासलिवनोदोपादिचिदोपादिपादिताः उदाप्रमुदितां सूर्यस्य स्थिः उदा सूर्यस्य सम्प्रादिदेवानां देशलं प्रभोः प्रभास्करो महादेवदीपोऽयं प्रतिगृह्यतां प्रभृतोपमाघ्रामयामि ओम
वर्षे वर्षे वेक्ति केदारदेवताभ्यस्यावसरार्थं सर्वधान्ततं ते पूजानन्तरम् अवसरार्थं सर्वधान्तं च नारिकेलफलान् निवेदनं समर्पयामि आकुपट्टुवाडि नारिकेलफलान् निवेदनं समर्पयामि फलान् निवेदयामि दाडिमीफलान् निवेदयामि फलान् निवेदयामि विशेषावसरार्थं क्षीरान् निवेदयामि फलान् निवेदयामि मासावपादिकान् निवेदयामि चित्रान् निवेदयामि नोदकान् निवेदयामि गुरोदकान् निवेदयामि विद्यावाचां तदा वृत्रादिभ्यनन्दस्सौतो दुष्णस्वेदेव अवञ्चन्दव्रतस्तस्य मध्ये मध्ये पाणिं समर्पयामि पादयोः पाद्यं समर्पयामि केदारदेवताय नमः पादयोः पाद्यं समर्पयामि केदारदेवताभ्यो नमः हस्तयोः अर्घ्यं समर्पयामि केदारदेवताय नमः आचमनं समर्पयामि आज्यमर्घ्यमाचमनं समर्पयामि आयुष्णर्मणशेधहस्यन्द्रो वासो अस्य वीरयोजनातः वृक्षदगं दजनमाचकार मुखवासनार्थं ताम्बूलं समर्पयामि तदवन्नविहायुषेरब्दायो सीततनो हृजन्नवदन्विणः चतुस्य वदन्दरसयामि नीराजनं दर्शयामि नीराजनानन्तरं दुग्धाचमनं समर्पयामि नमस्करोमि जय रमारमण ओम हरशंभो महादेवा विश्वे श्यामवल्लभा शिवशंकर सर्वात्मा नीलकंठ नमोस्तुते केदारेश्वर देवताभ्यो नमः नमस्कारान् समर्पयामि ओम अभीष्टसिद्धि कुरु मे देव शिवा शिवाभि महेश्वरा भक्तानां वरदानार्थं मूर्तिकृते कलेवर केदारदेवताभ्यो केदारेश्वराय नमः प्रार्थनं समर्पयामि ओम सकलोपचार पूजां समर्पयामि नक्षत्र पुष्पाणि सकलोपचार पूजां समर्पयामि सकलोपचार पूजां समर्पयामि केदारदेवताय नमः सकलोपचार पूजां समर्पयामि स्तोत्रग्रहणं करिष्ये स्तोत्रान्